अथातो बस्तिविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। वातोल्बणेषु दोषेषु वाते वा बस्तिरिष्यते। उपक्रमाणां सर्वेषां सोग्रणीस्त्रिविधस्तु सः। निरूहोन्वासनं बस्तिरुत्तरस्तेन साधयेत्। गुल्मानाः खुडप्लीह शुद्धातिसारशूलिनः। जीर्णज्वरप्रतिश्याय शुक्रानिलमलग्रहान्। वर्ध्माश्मरीरजोनाशान् दारुणाश्चानिलामयान्। अनास्थाप्यास्त्वतिस्निग्धक्षतोरस्को भृशङ्कृशः। आमातिसारीवमिमान् संशुद्धो दत्तनावनः। श्वासकासप्रसेकार्षो हिद्मद्धानाल्पवह्नयः। शूनपायुः कृतहारो बद्धच्छिद्रोदकोदरी। कुष्ठी च मधुमेही च मासान् सप्त च गर्भिणी। आस्थाप्या एव चान्वास्या विशेषादतिवह्नयः। रूक्षाः केवलवातार्ता नानुवास्यास्त एव च। येनास्थाप्यास्तथा पाण्डुकामलामेहपीनसाः। निरन्नप्लीहविड्भेदि गुरुकोष्ठकफोदराः। अभिष्यन्ति भृशस्थूलकृमिकोष्ठाढ्यमारुताः। पीते विषेकरे पच्यां श्लीपदीगलगण्डवान्। तयोस्तु नेत्रं हेमादिधातुदार्वस्थिवेणुजम्। गोपुच्छाकारमच्छिद्रं श्लक्ष्णर्जुगुलिकामुखम्। ऊनेऽब्देञ्च पूर्णेऽस्मिन्ना सप्तभ्योऽङ्गुलानि षट्। सप्तमे सप्ततान्यष्टौ द्वादशे षोडशे नव। द्वादशैव परं विंशाद्वीक्ष्य वर्षान्तरेषु च। वयोबलशरीराणि प्रमाणमभिवर्धयेत्। स्वाङ्गुष्ठेन समं मूले स्थौल्येनाग्रे कनिष्ठया। पूर्णेऽब्देऽङ्गुलमादाय तर्धार्धप्रवर्धितम्। त्यङ्गुलं परमं छिद्रं मूलेऽग्रे वहते तु यत्। मुद्गं माशङ्कलायं च क्लिन्नकर्कन्धुकं क्रमात्। मूलाच्छिद्रप्रमाणेन प्रान्ते घटितकर्णिकम्। वर्त्याग्रे पिहितं मूले यथा स्वं ह्यङ्गुलान्तरम्। कर्णिकाद्वितयन्नेत्रे कुर्यात्तत्र च योजयेत्। अजाविमहिषादीनां बस्तिं सुमृदितं दृढम्। कषायरक्तं निश्छिद्रग्रन्थिगन्धशिरं तनुम्। ग्रथितं साधुसूत्रेण सुखसंस्थाप्य भेषजम्। बस्त्यभावेऽङ्कपादं वान्यसेद्वासोऽथवा घनम्। निरूहमात्रा प्रथमे प्रकुञ्चो वत्सरे परम्। प्रकुञ्चवृद्धिः प्रत्यब्दं यावच्छट्प्रसृतास्ततः। प्रसृतं वर्धयेदूर्ध्वं द्वादशाष्टादशस्य तु। आसप्ततेरिदं मानन्दशैव प्रसृताः परम्। यथा यथन्निरूहस्य पादो मात्रानुवासने। आस्थाप्नेहितं स्विन्नं शुद्धं लब्धबलं पुनः। अन्वासनार्हं विज्ञाय पूर्वमेवानुवासयेत्। शीते वसन्ते च दिवारात्रौ केचित्ततोऽन्यदा। अभ्यक्तस्नातमुचितात्पादहीनं हितं लघु। अस्निग्धरूक्षमशितं सानुपानन्द्रवादि च। कृतचङ्क्रमणं मुक्तविण्मूत्रं शयने सुखे। नात्युच्छ्रितेन चोच्छीर्षे संविष्टं वामपार्श्वतः। सङ्कोच्य दक्षिणं सक्थिप्रसार्य च ततो परम्। अथास्य नेत्रं प्रणयेत् स्निग्धे स्निग्धमुखङ्गुदे। उच्छ्वास्य बस्तेर्वदने बद्धे हस्तमकम्पयन्। पृष्ठवंशं प्रति ततो नातिद्रुतविलम्बितम्। नातिवेगन्न वा मन्दं सकृदेव प्रपीडयेत्। सावशेषं च कुर्वीत वायुःशेषे हि तिष्ठति। दत्ते तूत्तानदेहस्य पाणिना ताडयेत् स्फिजौ। तत्तान तथा शय्यां पादतश्च त्रिरुक्षिपेत्। ततः प्रसारिताङ्गस्य सोपधानस्य पार्ष्णिके। आहन्यान्मुष्टिनाङ्गं च स्नेहेनाभ्यज्य मर्दयेत्। वेदनार्तमिति स्नेहो न हि शीघ्रं निवर्तते। योज्यः शीघ्रं नृत्तेऽन्यस्नेहो तिष्ठन्न कार्यकृत्। दीप्ताग्निं त्वागतस्नेहं सायास्ने भोजयेल्लघु। निवृत्तिकालः परमस्त्रयो यामास्ततः परम्। अहोरात्रमुपेक्षेत परतः फलवर्तिभिः। तीक्ष्णैर्वा बस्तिभिः कुर्याद्यत्नं स्नेहनिवृत्तये।
अतिरौक्ष्यादनागच्छन्न चेज्जाड्यादिदोषकृत् उपेक्षेतैव हि ततोऽध्युषितश्च निशां पिबेत् प्रातर्नागरधान्याम्भः कोष्णं केवलमेव वा अन्वासयेत् तृतीयेन्हि पञ्चमे वा पुनश्च तम् यथा वा स्नेहपक्तिः स्यादतोऽत्युल्बणमारुतान् व्यायाननित्यान् दीप्ताग्नीन् रूक्षांश्च प्रतिवासरम् इति स्नेहैस्त्रिचतुरैः स्निग्धे स्रोतो विशुद्धये निरूहं शोधनं युञ्ज्यादस्निग्धे स्नेहनन्तनोः पञ्चमेऽथ तृतीये वा दिवसे साधके शुभे मध्याह्ने किञ्चिदावृत्प्रयुक्ते बलिमङ्गले अभ्यक्तस्वेदितोत्सृष्टमलन्नातिबुभुक्षितम् अवेक्ष्य पुरुषं दोषभेषजादीनि चादरात् बस्तिं प्रकल्पयेद्वैद्यस्तद्विद्यैर्बहुभिः सह क्वाथयेद्विंशतिफलं द्रव्यस्याष्टौ फलानि च ततः क्वाथाच्चतुर्थांशं स्नेहं वाते प्रकल्पयेत् पित्ते स्वस्थे च षष्ठांशमष्टमांशं कफेऽधिके सर्वत्र चाष्टमं भागं कल्काद्भति वा यथा नास्यच्छ सान्द्रता बस्तेः फलमात्रं गुडस्य च मधुपट्वादिशेषं च युक्त्या सर्वं तदेकतः उष्णाम्बुकुम्भीबाष्पेण तप्तं खजसमाहतं प्रक्षिप्य बस्तौ प्रणयेत्पायौ नात्युष्णशीतलम् नातिस्निग्धं न वा रूक्षं नातितीक्ष्णं न वा मृदु नात्यच्छसान्द्रं नो नातिमात्रं नापटु नाति च लवणं तद्वदम्लं च पठन्त्यन्ये तु तद्विदः मात्रान् त्रिपलिकां क्रिया स्नेहमाक्षिकयोः पृथक् कर्षार्धं माणिमन्थस्वस्थे कल्कपलद्वयम् सर्वद्रवाणां शेषाणां फलानि दश कल्पयेत् माक्षिकं लवणं स्नेहं कल्कं क्वाथमिति क्रमात् आवपेतनिरूहाणामेष संयोजने विधिः उत्तानो दत्तमात्रे तु निरूहे तन्मना भवेत् कृतोपधानः सञ्जातवेगश्चोत्कटकः सृजेत् आगतौ परमः कालो मुहूर्तो मृत्यवे परम् तत्रानुलोमिकं स्नेहक्षारमूत्राम्लकल्पितम् त्वरितं स्निग्धतीक्ष्णोष्णं बस्तिमन्यं प्रपीडयेत् विदद्यात्फलवर्तिं वा स्वेदनोत्रासनादि च स्वयमेव निवृत्ते तु द्वितीयो बस्तिरिष्यते तृतीयोऽपि चतुर्थोऽपि यावद्वा सुनिरूढता विरिक्तवच्च योगादीन् विद्याद्योगे तु भोजयेत् कोष्णेन वारिणा स्नातं तनुधन्वरसौदनम् विकारा ये निरूढस्य भवन्ति प्रचलैर्मलैः ते सुखोष्णाम्बुसिक्तस्य यान्ति भुक्तवतः शमम् अथवातार्दितं भूयः सद्य एवानुवासयेत् सम्यग्घीनाति योगाश्च तस्युः स्नेहपीतवत् किञ्चित्कालं स्थितो यश्च सपुरेशो निवर्तते सानुलोमानिलस्नेहस्तत्सिद्धमनुवासनम् एकन्त्रीन् वा बलासेतु स्नेहबस्तीन् प्रकल्पयेत् पञ्च वा सप्त वा पित्तेन वैकादश वा निले पुनस्ततोऽप्ययुग्मास्तु पुनरास्थापनं ततः कफपित्तानिलेष्वन्नं यूषक्षीररसैः क्रमात् वातघ्नौषधनिष्क्वाथत्रिवृता सैन्धवैर्युतः बस्तिरेकोनिले स्निग्धस्वाद्वं लोष्णो रसान्वितः न्यग्रोधादिगणक्वाथ पद्मकादिसितायुतौ पित्ते स्वादुहिमौ साज्यक्षीरे क्षुरसमाक्षिकौ आरग्वधादिनिष्क्वाथ वत्सकादियुतास्त्रयः रूक्षाः सक्षौद्रगोन्द्रास्तीक्ष्णोष्णकटुकाः कफे त्रयस्ते सन्निपातेऽपि दोषान् घन्ति यतः क्रमात् त्रिभ्यः परं बस्तिमतो नेच्छन्त्यन्ये चिकित्सकाः न हि दोषश्चतुर्थोऽस्ति पुनर्दीयेतयं प्रति उत्क्लेशनं शुद्धिकरं दोषाणां शमनं क्रमात् त्रिधैव कल्पयेद्वस्तिमित्यन्येऽपि प्रचक्षते दोषौषधादिबलतः सर्वमेतत्प्रमाणयेत् संयन्निरूढलिङ्गं तु नासम्भाव्यनिवर्तयेत् प्राक्स्नेह एकः पञ्चान्ते द्वादशास्थापनानि च सान्वासनानि कर्मैवं बस्तयस्त्रिंशदीरिताः कालः पञ्चदशैको प्राक्स्नेहोऽन्ते त्रयस्तथा
षट्पञ्चबस्त्यन्तरिता योगोष्टौ बस्तयोऽत्र तु त्रयो निरूहा स्नेहाश्च स्नेहावाद्यन्तयोरुभौ स्नेहबस्तिन्निरूहं वा नैकमेवातिशीलयेत् उत्क्लेशाग्निवधौ स्नेहान्निरूहान् मरुतो भयम् तस्मान्निरूढस्नेह्यस्यान्निरूह्यश्चानुवासितः स्नेहशोधनयुक्त्यैवं बस्तिकर्म त्रिदोषजित् ह्रस्वया स्नेहपानस्य मात्रया योजितः समः मात्राबस्तिस्मृतस्नेहः शीलनीयः सदा च सः बालवृद्धाध्वभारस्त्रिव्यायामासक्तचिन्तकैः वातभग्नाबलाल्पाग्निनृपेश्वरसुखात्मभिः दोषघ्नो निष्परिहारो बल्यः सृष्टमलः सुखः बस्तौ रोगेषु नारीणां योनिगर्भाशयेषु च वित्रास्थापनशुद्धेभ्यो विदध्याद्बस्तिमुत्तरम् आतुराङ्गुलमानेन तन्नेत्रं द्वादशाङ्गुलम् वृत्तङ्गोपुच्छवन्मूलमध्ययोः कृतकर्णिकम् सिद्धार्थकप्रवेशाग्रं फ्लक्ष्णं हेमादिसम्भवम् कुन्दाश्वमारसुमनः पुष्पवृन्तोपमं दृढम् तस्य बस्तिर्मृदुलघुर्मात्रा शुक्तिर्विकल्प्य वा अथ स्नाताशितस्यास्य स्नेहबस्तिविधानतः ऋजोः सुखोपविष्टस्य पीठे जानुसमे मृदौ हृष्टे मेढ्रे स्थिते चर्जौ शनैः स्रोतो विशुद्धये सूक्ष्मां शलाकां प्रणयेत्तया शुद्धेऽनुसेवनी आमेहनान्तन्नेत्रं च निष्कम्पङ्गुदवत्ततः पीडितेऽन्तर्गते स्नेहे स्नेहबस्तिक्रमो हितः बस्तीननेन विधिना दद्यात्रींश्चतुरोऽपि वा अनुवासनवच्छेषं सर्वमेवास्य चिन्तयेत् स्त्रीणामार्तवकाले तु यो निर्गृह्णात्यपावृते विदधीत तदा तस्मादनृतावपि चात्यते योनिविभ्रंशशूलेषु योनिव्यापद्यसृग्दरे नेत्रं दशाङ्गुलं मुद्गप्रवेशं चतुरवुलम् अपत्यमार्गे योज्यं स्याद्यङ्गुलं मूत्रवर्त्मनि मूत्रकृच्छ्रविकारेषु बालानां त्वेकमङ्गुलम् प्रकुञ्चो मध्यमा मात्रा बालानां शुक्तिरेव तु तानायाः शयानायाः सम्यक् सङ्कोच्य सक्थिनी ऊर्ध्वजान् वा स्त्रिचतुरानहोरात्रेण योजयेत् बस्तीं श्रीरात्रमेवञ्च स्नेहमात्रां विवर्धयन् त्रिहमेव च विश्रभ्य प्रणिदध्यात् पुनस्त्र्यहम् पक्षाद्विरेको वमिते ततः पक्षान्निरूहणम् सद्यो निरूढश्चान्वास्यः सप्तरात्राद्विरेचितः यथा कुसुम्भादियुतात्तो याद्रागं हरेत्पटः तथा द्रवीकृताद्देहाद्बस्तिर्निर्हरते मलान् शाखागताः कोष्ठगताश्च रोगा मर्मोर्ध्वसर्वावयवाङ्गजाश्च ये सन्ति तेषान्न तु कश्चिदन्यो वायोः परं जन्मनि हेतुरस्ति विक्ष्लेष्मपित्तादिमलोच्चयानां विक्षेपसंहारकरः स यस्मात् तस्यातिवृद्धं शशमायन्यायद्बस्तेर्विना भेषजमस्ति किञ्चित् तस्माच्चिकित्सार्धपदिष्टः कृत्स्ना चिकित्सापि च बस्तिरेकैः तथा निजागन्तु विकारकारिरक्तौषधत्वेन शिराव्यधोऽपि इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने बस्तिविधिर्नामैकोनविंशतितमोऽध्यायः।